नमस्काराः, स्वागतमत्र भवतां समेषाम् ई-संस्कृतपाठशालायाम्। अहमस्मि ललितकुमारत्रिपाठी, राष्ट्रीयसंस्कृतसंस्थानस्य गङ्गानाथझा-परिसरे व्याकरणविभागे आचार्यः। अद्य वयं वैयाकरणसिद्धान्तकौमुदीमाश्रित्य द्वितीयं पाठं पठिष्यामः। अस्य पाठस्य प्रधानः पाठ्यांशः वर्तते द्वितीया विभक्तिपरिचयः। अस्मिन् पाठे अस्माभिः द्वितीयाविभक्तेः परिचयः अपि च कतिचन सूत्राण्यपि अध्येष्यन्ते। सर्वतः प्रथमम् अस्माभिः अत्र ज्ञास्यते यत् द्वितीयाविभक्तेः द्वौ भेदौ भवतः कारकद्वितीया, कारकेतरद्वितीया च। कारकद्वितीया तावत् कर्मणि द्वितीया भवति, कारकेतरद्वितीया तावत् बहुविधा भवितुमर्हति। अस्मिन् पाठे अस्माभिः कर्मणो भेदाः अपि ज्ञास्यन्ते। कर्म तावत् द्विविधं भवति, ईप्सितं कर्म, ईप्सितभिन्नं च कर्म। ईप्सितभिन्नं कर्म तावत् चतुर्विधं भवति। औदासीन्येन प्राप्यं, कर्तुः अनीप्सितं, संज्ञान्तरैः अनाख्यातम्, अन्यपूर्वकं चेति भेदेन। अस्माभिः अस्मिन् पाठे त्रीणि सूत्राण्यपि अध्येष्यन्ते, यानि कर्मसंज्ञाविधायकानि वर्तन्ते। प्रथमं तावत् अस्माभिः कर्तुरीप्सिततमं कर्म इति सूत्रं पठिष्यते। ततः परमस्माभिः तथा युक्तं चानीप्सितम् इत्यपि सूत्रं यथा कौमुदी व्याख्यानम् अध्येष्यते। अनन्तरं च अस्माभिः अकथितं च इति सूत्रं पठिष्यते। अत्र समागतानाम् उदाहरणानामपि अस्माभिः परिचयः व्याख्यानं च प्राप्स्यते। सम्प्रति वयं द्वितीयायाः विषये परिचयं प्राप्नुमः। कर्ता स्वक्रियया यं फलाश्रयत्वेन सम्बद्धुम् इच्छति तद् ईप्सितं कर्म भवति। यथा बालकः विद्यालयं गच्छति इति वाक्ये विद्यालयः ईप्सितं कर्म वर्तते। अस्य वाक्यस्य वक्तुः अनुसारम् अत्र कर्ता स्वक्रियया विद्यालयं सम्बद्धुम् इच्छति। यत् कर्म कर्तुः क्रियया फलाश्रयत्वेन सम्बद्धं तु भवति, किञ्च कर्ता तत्र उदासीनः भवति, तद् ईप्सितभिन्नम् औदासीन्येन प्राप्यं कर्म भवति। यथा बालकः विद्यालयं गच्छन् मार्गस्थं तृणं स्पृशति। अत्र बालकस्य गमनक्रियया आनुषङ्गिकरूपेण तृणस्य स्पर्शः भवति। अत्र तृणम् ईप्सितभिन्नम् औदासीन्येन प्राप्यं कर्म भवति। कर्ता यत् स्वक्रियया सम्बद्धुं तु न इच्छति, किञ्च तत् कर्तुः क्रियाजन्यफलस्य आश्रयो भवति, तद् ईप्सितभिन्नं कर्म द्वेष्यं कर्म भवति। यथा देवदत्तः ओदनं भुञ्जानः विषं भुङ्क्ते। अत्र विषम् ईप्सितभिन्नं द्वेष्यं कर्म वर्तते। अपादानादिसंज्ञायाः अविवक्षायां यद्वा कारकान्तरस्य अप्राप्तौ सत्यां यत् धातुविशेषस्य प्रयोगे कर्म भवति, तत् संज्ञान्तरैः अनाख्यातं कर्म भवति। प्रधानकर्मापेक्षया एतत् गौणं कर्म उच्यते। यथा गोपालकः गां दुग्धं दोग्धि। अत्र दुग्धातोः प्रयोगे गोः अपादानत्वस्य अविवक्षायां गौडकर्मत्वं भवति। भिक्षुकः राजानं धनं याचते। अत्र याचधातोः प्रयोगे राज्ञः अन्यकारकत्वस्य अप्राप्तौ गौडकर्मत्वं भवति। केचन अत्र राज्ञः अपादानत्व अविवक्षायां गौडकर्मत्वं प्रतिपादयन्ति। पाचकः तण्डुलान् ओदनं पचति। अत्र तण्डुलानां करणत्वस्य अविवक्षायां गौडकर्मत्वं सिद्ध्यति। न्यायाधीशः अपराधिनं 1000 रूप्यकाणि दण्डयति। अपराधिनः अवधत्व अविवक्षायाम् अत्र गौडकर्मत्वं भवति। कृष्णः व्रजं गां रुणद्धि। अत्र व्रजस्य अधिकरणत्व अविवक्षायां गौडकर्मत्वं भवति। शिष्यः गुरुं प्रश्नं पृच्छति। अत्र गुरोः करणत्व अविवक्षायां गौडकर्मत्वं भवति। भक्तः वृक्षं पुष्पाणि चिनोति। अत्र वृक्षस्य अपादानत्व अविवक्षायां गौडकर्मत्वं भवति। पिता पुत्रं नीतिं ब्रवीति। अत्र पुत्रस्य सम्प्रदानत्व अविवक्षायां गौडकर्मत्वं भवति। आचार्यः शिष्यान् धर्मं शास्ति। अत्रापि शिष्याणां सम्प्रदानत्व अविवक्षायां गौडकर्मत्वं वर्तते। एवमेव सुरेशः रमेशं 1000 जयति। अत्र रमेशस्य अपादानत्वाविवक्षायां गौणकर्मत्वं सिद्ध्यति। तथैव देवाः क्षीरनिधिम् अमृतं मथनन्ति। अत्र क्षीरनिधेः
अपादानत्वस्य अविवक्षायां गौणकर्मत्वं सिद्ध्यति। तथैव चौरः धनिकं कोटिं रूप्यकाणि मुष्णाति, अत्र धनिकस्य अपादानत्व अविवक्षायां गौणकर्मत्वं वर्तते। एवमेव गोपालकः सायंकाले गां गृहं नयति, रावणः सीतां लङ्कां हरति, बालकः अजां ग्रामं कर्षति, भारवाहकः भारं भाण्डागारं वहति। एतेषु वाक्येषु क्रमशः गृहस्य, लङ्कायाः, ग्रामस्य, भाण्डागारस्य च अधिकरणत्वाविवक्षायां गौणकर्मत्वं बोध्यम्। सम्प्रदानादिसंज्ञायां प्राप्तायां सत्यां यस्य कर्मत्वं भवति तद् अन्यपूर्वकं कर्म भवति। यथा क्रूरम् अभिक्रुध्यति, अत्र क्रूरः क्रोधस्य सम्प्रदानं वर्तते। अभिपूर्वकक्रुद्धातोः प्रयोगे तस्य कर्मसंज्ञा भवति। एवमेव शिवः हिमालयम् अधिशेते, विष्णुः वैकुण्ठम् उपवसति, उपसर्गविशेषप्रयोगे अत्र अनयोः कर्मत्वं सम्पद्यते। कर्मणः एते समेऽपि भेदाः अस्माभिः पाणिनीयसूत्रानुरोधेन अध्येतव्याः सन्ति। महर्षिणा पाणिनिना अष्टाध्याय्यां कारके इति सूत्रस्य अधिकारे सर्वाणि कारकाणि प्रथमाध्यायस्य चतुर्थपादे बोधितानि सन्ति। विभक्तिविधायकानि सूत्राणि च अनभिहिते इत्यस्य अधिकारे बोधितानि वर्तन्ते। भट्टोजीदीक्षितः वैयाकरणसिद्धान्तकौमुद्यां द्वितीयाबोधनक्रमे कारके इत्यधिकारे प्रथमं कर्मबोधकं प्रधानं सूत्रं कर्तुरीप्सिततमं कर्म इति बोधयित्वा अनभिहिते इत्यधिकारे कर्मणि द्वितीया इति सूत्रं प्रबोध्य कर्मसंज्ञाविधायकानि अन्यानि सूत्राणि बोधयति। अस्मिन् पाठे वयं वैयाकरणसिद्धान्तकौमुदीग्रन्थात् कारकद्वितीयां पठिष्यामः। कारकद्वितीयायाः प्रथमं सूत्रं वर्तते कारके। कारके इत्यधिकृत्य वक्ष्यमाणाः अपादान, सम्प्रदान, करण, अधिकरण, कर्म, कर्तृ, हेतुसंज्ञाः भवन्ति इति अस्य सूत्रस्य तात्पर्यं वर्तते। क्रियाजनकं क्रियान्वयी वा कारकं भवति। करोति क्रियां निर्वर्तयति इति कारकशब्दस्य व्युत्पत्तिः। कारके इति प्रथमार्थे सप्तमी। अग्रिमसूत्रेषु अनुवृत्तं कारकपदं प्रथमान्तत्वेन अन्वेति। महाभाष्ये कारकशब्दस्य क्रियारूपोऽपि अर्थः कृतः वर्तते। तथा सति कारके इत्यस्य क्रियायाम् इत्यर्थः सम्पद्यते। तस्यार्थः भवति क्रियायां विषये। वैयाकरणसिद्धान्तकौमुद्यां कारके इति प्रथमार्थे सप्तमी इत्येव पक्षः प्रस्तुतः वर्तते। सम्प्रति वयं कर्तुरीप्सिततमं कर्म इति सूत्रं पठामः। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। कर्तुः किं माशेष्वश्वं बध्नाति, कर्मण ईप्सिता माशाः न तु कर्तुः। तमग्रहणं किं पयसा ओदनं भुङ्क्ते। कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थम्, अन्यथा गेहं प्रविशति इत्यत्रैव स्यात्। त्रिपदमिदं संज्ञासूत्रं। कर्तुः इति षष्ठैकवचनान्तं, ईप्सिततममिति प्रथमैकवचनान्तं, कर्म इति प्रथमैकवचनान्तं पदम्। अत्र सूत्रे कारके इति अधिक्रियते। कर्ता स्वक्रियया यम् अर्थं सम्बद्धुम् इच्छति स कारकसंज्ञः सन् कर्मसंज्ञको भवति इति सूत्रार्थः। यथा हरिं भजति इत्यत्र हरिः कर्म वर्तते। अत्र सूत्रे कर्तुः इत्यत्र तस्य च वर्तमाने इति सूत्रेण षष्ठी वर्तते। सूत्रे ईप्सितशब्दः यौगिकः वर्तते। आप्धातोः सन् प्रत्यये कृते ईप्स इति सन्नन्ताद्धातोः मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रेण वर्तमानकाले तप्रत्यये ईप्सितशब्दः व्युत्पाद्यते। ईप्सितशब्दात् अतिशये अर्थे तमप्रत्यये कृते ईप्सितम् इति शब्दः व्युत्पाद्यते। आप्लि इति धातुः व्याप्तिरूपे अर्थे वर्तते। सन् प्रत्ययस्य अर्थः इच्छा वर्तते। तप्रत्ययस्य अर्थः विषयः वर्तते। अत्र वर्तमानकालरूपः अर्थः अविवक्षितः। तमप्रत्ययस्य अर्थः प्रकर्षः अस्ति। कर्तृशब्दस्य अर्थः क्रियाश्रयः भवति। कर्तृशब्दार्थे क्रिया विशेषणीभूता भवति। अतः अस्य सूत्रस्य अर्थः एवं सम्पद्यते। कर्ता स्वक्रियया यं व्याप्तुम् अर्थात् सम्बद्धुम् इच्छति तत् कर्म भवति। अत्र तमग्रहणेन प्रकर्षः लभ्यते। तस्मात् ईप्सिततमयोः मध्ये भेदः कर्तुं शक्यते। अस्मिन् सूत्रे तमपः प्रयोगः
वारणार्थानाम् ईप्सितः इति सूत्रम् अस्य अपवादभूतं न स्यात् एतदर्थं कृतः वर्तते। कर्तुः किं माशेषु अश्वं बध्नाति, कर्मणा ईप्सिता माशाः न तु कर्तुः। यदि अस्मिन् सूत्रे कर्तुः इति पदं न स्यात् तर्हि ईप्सिततमं कर्म इत्येवं सूत्रं स्यात्। तथा हि कारके इति अधिकारात् लब्धस्य कारकपदस्य षष्ठ्यन्ततया विपरिणामेन कारकस्य ईप्सिततमं कर्म भवति इति सूत्रार्थो जायेत। तथा सत्यपि बालकः विद्यालयं गच्छति इति वाक्ये बालकस्य कर्तृकारकत्वात् तस्य यः ईप्सिततमः विद्यालयः वर्तते तस्य कर्मसंज्ञा सिद्ध्यति एव। एवं च ईप्सिततमं कर्म इत्येव सूत्रम् अस्तु। सूत्रे कर्तृपदस्य किं प्रयोजनम् इति प्रश्नः। तस्य समाधाने वैयाकरणसिद्धान्तकौमुद्यां यदुक्तं कर्मणा ईप्सिता माशा न तु कर्तुः, तस्य अयम् आशयः। ईप्सिततमं कर्म इत्येवं सूत्रे सति कर्तृपदाभावे यस्य कस्यापि कारकस्य यद् ईप्सिततमं वर्तते तस्य कर्मसंज्ञा भवेत्। तथा हि देवदत्तः माशेषु अश्वं बध्नाति इत्यत्र अश्वरूपस्य कर्मकारकस्य ईप्सितं भूतानां माशानामपि कर्मसंज्ञा स्यात्। तन्माभूत् एतदर्थं सूत्रे कर्तुः इति पदम् अपेक्षितम्। कर्तृपदस्य तत्र ग्रहणेन कर्तुः ईप्सिततमस्य एव कर्मसंज्ञा न तु अन्येषां कर्मादिकारकाणाम् इत्येवं तात्पर्यं भवति। देवदत्तः माशेषु अश्वं बध्नाति इत्यत्र कर्ता देवदत्तः, तस्य ईप्सिततमः अश्वः न तु माशाः, अतो माशानां कर्मसंज्ञा नैव भवति। तमग्रहणं किं पयसा ओदनं भुङ्क्ते। अस्याः पङ्क्तेः द्विधा व्याख्यानं वर्तते। एकस्य व्याख्यानस्य अनुसारम् अस्याः पङ्क्तेः अयमाशयः। सूत्रे तमग्रहणाभावे कर्तुरीप्सितं कर्म इत्येवं सूत्रं स्यात्। तथा हि पयसा ओदनं भुङ्क्ते इत्यत्र पयः करणं सदपि ईप्सितं वर्तते, अतः पयसः अपि कर्मसंज्ञा स्यात्। तमप्रत्ययस्य ग्रहणे सति पयः यद्यपि ईप्सितं सत्करणम्, ओदनं तु ईप्सिततमम्, अतः पयसः कर्मसंज्ञा न भवति। यदा पयः अपि ईप्सिततमत्वेन विवक्षितं तदा तु पयसः अपि कर्मसंज्ञा भवत्येव। एतादृशम् अभिप्रायं तत्त्वबोधनीकारः प्रकटयति। श्रीमान् नागेशभट्टः सिद्धान्तकौमुद्याः इमां पङ्क्तिं भिन्नरूपेण व्याचष्टे। तस्य अनुसारं तमग्रहणं किं पयसा ओदनं भुङ्क्ते इति अवयवद्वारा समुदाये प्रश्नः वर्तते। अर्थात् यदि तममन्तम् ईप्सिततमम् इति पदं सूत्रे न स्यात् अपितु तस्य स्थाने उद्देश्यम् इति पदं स्यात् तर्हि कर्तुरुद्देश्यं कर्म इत्येवं सूत्रं स्यात्। तदा पयसा ओदनं भुङ्क्ते इत्यत्र पयसः अपि कर्मसंज्ञा स्यात्। नागेशानुसारं कृतभोजनः अपि देवदत्तः पयसः उद्देश्येन ओदनभक्षणे प्रवर्तते, तदा इदं प्रत्युदाहरणं वर्तते। अतः पयसः उद्देश्यत्वात् तस्य कर्मसंज्ञा स्यात्। ईप्सिततमम् इति पदस्य उपादानेन तु व्युत्पत्तिलभ्यः अर्थः यः सूत्रार्थविवरणे व्याख्यातः सः लभ्यते, अतः पयसः कर्मसंज्ञा न भवति। यद्यपि कर्तुः उद्देश्यं पयः वर्तते तथापि कर्ता स्वक्रियाजन्यफलाश्रयत्वेन ओदनं सम्बद्धुम् इच्छति, अतः ओदनस्यैव कर्मसंज्ञा, पयसस्तु करणसंज्ञा भवति। यदा तु पयसः अपि कर्तुः क्रियाजन्यफलाश्रयीय इच्छोद्देश्यत्वेन विवक्षा तदा तस्यापि कर्मसंज्ञा इष्टैव। नागेशभट्टः सूत्रे केवलं तमपः ग्रहणस्य फलम् एवं व्याचष्टे। यदि सूत्रे तमप्रत्ययस्य प्रयोगं विना कर्तुरीप्सितं कर्म इत्येवं सूत्रं स्यात् तर्हि वारणार्थानाम् ईप्सितः इति सूत्रम् अस्य सूत्रस्य अपवादभूतं स्यात्। तस्मात् वारणार्थकधातुप्रयोगे ईप्सितमात्रस्य अपादानसंज्ञा स्यात्। ईप्सिततमम् अपि ईप्सितं भवत्येव, अतः यवेभ्यः गां वारयति इत्यत्र गोः अपि अपादानसंज्ञा स्यात्। यदा तु कर्तुरीप्सिततमं कर्म इत्यत्र तमप्रत्ययस्य प्रयोगः तदा वारणार्थकधातुप्रयोगे ईप्सितानां यवानाम् अपादानसंज्ञा ईप्सिततमस्य गोः कर्मसंज्ञा भवति। अतः ईप्सितस्य ईप्सिततमस्य च विषयविभागात् उभयोः सूत्रयोः बाध्यबाधकभावः न जायते। अतः ईप्सित ईप्सिततमयोः विषयविभागार्थम् अत्र सूत्रे तमग्रहणं कर्तव्यम् इति श्रीमतः नागेशभट्टस्य व्याख्यानम्।
कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थम्, अन्यथा गेहं प्रविशति इत्यत्रैव स्यात्। अष्टाध्याय्याम् अधिशींस्थासां कर्म इति पूर्ववर्तिनि सूत्रे कर्मपदं वर्तते एव। ततः एव अस्मिन् सूत्रेपि कर्मपदस्य अनुवृत्त्या लाभः सिद्धः। अत्र सूत्रे पुनः कर्मग्रहणं किमर्थम् इति प्रश्नः। तस्येदं समाधानं वैयाकरणसिद्धान्तकौमुद्यां कृतं। यदि कर्तुरीप्सितमम् इत्येवं सूत्रं स्यात्, अस्मिन् सूत्रे अधिशींस्थासां कर्म इति सूत्रात् कर्मपदम् अनुवृत्तं स्यात्, तर्हि यथा अधिशींस्थासां कर्म इति सूत्रेण आधारस्य कर्मसंज्ञा क्रियते, तथा अनेन सूत्रेणापि आधारमात्रस्य कर्मसंज्ञा स्यात्। तेन गेहं प्रविशति इत्यत्र आधारस्य तु कर्मसंज्ञा भवेत्, आधारभिन्नानाम् अन्येषां कर्मसंज्ञा न स्यात्। अतः अत्र पुनः कर्मग्रहणं कृतम्। इदानीम् अनभिहिते इति सूत्रम्। अनभिहिते इत्यधिकृत्य एकपदमिदम् अधिकारसूत्रम्। अनभिहिते इति सप्तम्येकवचनान्तं पदं। न अभिहितम् अनभिहितं तस्मिन् अनभिहिते नै तत्पुरुषः समासः। वक्ष्यमाणा द्वितीयादिविभक्तिः यस्मिन् अर्थे विधीयते सोऽर्थः तिङ् कृत् तद्धित् समासादिभिः अनुक्तः अस्ति चेदेव सा विभक्तिः भवति इति तात्पर्यम्। कर्मणि द्वितीया, अनुक्ते कर्मणि द्वितीया स्यात्। हरिं भजति। अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रे इति प्रथमैव। अभिधानं च प्रायेण तिङ् कृत् तद्धित् समासैः। तिङ् हरिः सेव्यते, कृत् लक्ष्म्या सेवितः, तद्धित् शतेन क्रीतः शत्यः। समासः प्राप्तः आनन्दो यं स प्राप्तानन्दः। क्वचिन्निपातेनाभिधानं यथा वृषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम्। साम्प्रतम् इत्यस्य हि युज्यते इत्यर्थः। द्विपदमिदं सूत्रं कर्म इति सप्तम्येकवचनान्तं, द्वितीया इति प्रथमैकवचनान्तं पदम्। अनभिहिते इति अधिक्रियते। अनुक्ते कर्मकारके द्वितीया विभक्तिः भवति इति सूत्रार्थः। हरिं भजति इति उदाहरणम्। अत्र भजति इति कर्तरिप्रयोगः। भजति इत्यत्र तिङ् प्रत्ययेन कर्ता अभिहितः। कर्म तावत् अनभिहितं वर्तते, अतः कर्मवाचकात् हरिशब्दात् द्वितीया सम्पद्यते। अभिधानं च प्रायेण तिङ् कृत् तद्धित् समासैः। तिङ् हरिः सेव्यते, लक्ष्म्या सेव्यते हरिः इति पूर्णं वाक्यं वर्तते। अयं भावः लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण लकाराः सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मणि च विधीयन्ते। अकर्मकेभ्यः धातुभ्यः भावे कर्तरि च विधीयन्ते। हरिः सेव्यते इत्यत्र लकारः कर्मणि वर्तते, अतः अत्र तिङ् प्रत्ययेन कर्म अभिहितं वर्तते। कर्मणः अभिहितत्वात् अत्र कर्मवाचकात् हरिशब्दात् द्वितीया न भवति, अपितु प्रथमैव जायते। कृत् लक्ष्म्या सेवितः। तयोरेव कृत्यक्तखलर्थाः इति सूत्रानुसारं तप्रत्ययः भावकर्मणोः अर्थयोः विधीयते। अत्र तप्रत्ययः कर्मणि विहितः, अतः अत्र कर्मणो अभिहितत्वात् लक्ष्म्या सेवितः हरिः इत्यत्र कर्मवाचकात् प्रथमैव भवति। तद्धित् शतेन क्रीतः शत्यः। अत्र शतेन क्रीतः इति विग्रहे शत टा इति तृतीयान्तात् तेन क्रीतम् इत्यधिकारे शताच्च ठन्यतावशते इति सूत्रेण क्रीतार्थे अर्थात् क्रयणकर्मणि यत् प्रत्ययः वर्तते, अत्र कर्मणो अभिहितत्वात् शत्यशब्दात् प्रथमैव भवति। समास प्राप्तः आनन्दो यं स प्राप्तानन्दः। प्राप्तानन्द इत्यस्य अर्थः वर्तते आनन्दकर्तृकप्राप्तिकर्म। अत्र समासेन कर्मरूपः अर्थः अभिहितः वर्तते, अतः प्राप्तानन्दः इत्यत्र प्रथमैव भवति। क्वचिन्निपातेनाभिधानं यथा वृषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम्। साम्प्रतम् इत्यस्य हि युज्यते इत्यर्थः। संवर्ध्य स्वयं छेत्तुं वृषवृक्षः अपि असाम्प्रतम् इत्येवम् अन्वयः अत्र विवक्षितः। अत्र अन्वये संवर्ध्य स्वयं छेत्तुम् इत्यत्र अर्थतः वृषवृक्षः इति कर्मत्वेन गम्यते। तस्य शब्दशः अन्वयः नास्ति। शब्दशः अन्वये तु वृषवृक्ष इत्यस्मात् द्वितीयापत्तिः स्यात्। अत्र असाम्प्रतम् इत्यत्र न साम्प्रतम् असाम्प्रतम् इति नैतत्पुरुषः। साम्प्रतम् इत्यस्य अर्थः युज्यते इति भवति, असाम्प्रतम् इत्यस्य अर्थः न युज्यते इति भवति।
अत्र युज्यते इत्यर्थकेन साम्प्रतम् इति निपातेनापि कर्मणः अभिहितत्वात् कर्मवाचकात् विषवृक्षशब्दात् द्वितीया न भवति, अपितु प्रथमैव भवति। महाभाष्ये तु तिङ्कृत्यदित्समासैः परिसङ्ख्यानं कर्तव्यम् इति अनभिहिते सूत्रे उक्तम्। भाष्ये प्रायेण इति पदं नास्ति, तदनुसारं तिङ्कृत्यदित्समासैः एव अभिधानम् अङ्गीक्रियते, न तु निपातेन। वृषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इति वाक्ये छेत्तुम् इत्यत्र तुमुनः साधुत्वाय इष्यते इति क्रियापदम् अध्याहार्यम्। इष्यते इत्यत्र तिङ् प्रत्ययः कर्मणि वर्तते, तेनैव कर्मणः उक्तत्वात् प्रथमा, न तु निपातेन अभिधानम्। इदञ्च परिगणनं भाष्ये प्रत्याख्यातम्। एतत् सर्वं वैयाकरणसिद्धान्तकौमुद्याः व्याख्याने लघुशब्देन्दुशेखरे विस्तरेण विचारितं वर्तते। सम्प्रति तथा युक्तं चानीप्सितम् इति सूत्रं पठामः। ईप्सितमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसंज्ञं स्यात्। ग्रामं गच्छंस्तृणं स्पृशति, ओदनं भुञ्जानो विषं भुङ्क्ते। त्रिपदमिदं संज्ञासूत्रं। तथा युक्तम् इति प्रथमैकवचनान्तं, च इति अव्ययम्, अनीप्सितम् इति प्रथमैकवचनान्तं पदं कारके कर्म इति पदद्वयम् अनुवर्तते। न ईप्सितम् अनीप्सितं नैतत्पुरुषः। यथा कर्तुः क्रियया व्याप्तुम् इष्टतमं कारकं कर्म भवति, तथैव कर्तुः क्रियया व्याप्तुं यद् इष्टतमं नास्ति तदपि कारकं कर्मसंज्ञं भवति। ग्रामं गच्छंस्तृणं स्पृशति, ओदनं भुञ्जानो विषं भुङ्क्ते इति उदाहरणे कर्तुरीप्सितमं कर्म इति सूत्रेण प्रतिपादितं यत् कर्ता स्वक्रियया यं व्याप्तुम् इच्छति तत् कारकं कर्मसंज्ञकं भवति। किञ्च एतेन ग्रामं गच्छन् तृणं स्पृशति, ओदनं भुञ्जानो विषं भुङ्क्ते इत्यादौ तृणस्य विषस्य च कर्मसंज्ञा नैव प्राप्नोति, यतोहि कर्ता तृणं विषं वा स्वक्रियया फलाश्रयत्वेन सम्बद्धुं नेच्छति। अतः इदं सूत्रं कृतम्। यदि कर्तुरीप्सितं कर्म तथा युक्तं चानीप्सितम् इत्यनयोः सूत्रयोः स्थाने धातुपस्थाप्य फलशाली कर्म इत्येवम् उक्तं स्यात्, तदा तु अग्नेः माणवकं वारयति। अत्र अग्नेः अपादानसंज्ञार्थं कृतं वारणार्थानाम् ईप्सितः इति सूत्रम् अस्य सूत्रस्य अपवादभूतं स्यात्। तथा सति अग्नेर्माणवकं वारयति इत्यत्र माणवकस्यापि अपादानत्वं स्यात्। तथा न भवेत् इति धिया कर्तुरीप्सितमं कर्म इति सूत्रं कृतम्। कर्तुरीप्सितमं कर्म इति सूत्रे कृते सति द्वेष्य उदासीनकर्मणोः संग्रहार्थं तथा युक्तं चानीप्सितम् इत्यपि सूत्रं करणीयम् एव भवति। सम्प्रति अकथितं च इति सूत्रम् अध्येष्यामः। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। दुह्याच पचदण्ड रुधिप्रच्छिचिब्रूषासु जीमथमुषां कर्मयुक् स्यादकथितं तथा स्यान्निह्रीकृष्वहाम्। द्विपदमिदं संज्ञासूत्रम्। अकथितम् इति प्रथमैकवचनान्तं, च इति अव्ययपदं, न कथितम् अकथितं नैतत्पुरुषः। कर्म कारके इति पदद्वयम् अनुवर्तते। दुहादीनां द्वादशानां निप्रभृतीनां चतुर्णां मुख्यकर्मणा सह क्रियया सम्पद्यमानं कारकम् एव अपादानादिविशेषैः अकथितं सत् कर्मसंज्ञं भवति इति सूत्रार्थः। अपादानादिकारकाणां क्वचित् अविवक्षया क्वचिच्च अप्राप्त्या इयं कर्मसंज्ञा विधीयते। कर्मयुक्त्वं च धात्वर्थव्यापारात् प्राक् तदनन्तरं वा तत्सम्बद्धत्वं भवति। तत्र ब्रुविशासिविषये तु तदनन्तरं तत्सम्बद्धत्वं बोध्यं। गां दोग्धिपयः इत्यादीनि उदाहरणानि। अत्र अयं विषयः विचार्यते। दुहादीनां धातूनां योगे अपादानत्वादिरूपेण अविवक्षायाम् अप्राप्तौ वा कर्मसंज्ञा विधीयते, तदा सम्बद्धित्वेन विवक्षा अथवा कर्मत्वेन विवक्षा। भट्टोजीदीक्षितस्य मते अपादानत्वादिरूपेण अविवक्षायां सम्बन्धित्वेन विवक्षायाम् इयं कर्मसंज्ञा भवति। अतः शाब्दबोधे सम्बन्धित्वेनैव भानं भवति। नागेशभट्टमते तु अपादानत्वादि अविवक्षायां कर्मत्वेनैव विवक्षायाम् इयं कर्मसंज्ञा भवति। अतः गवादेः कर्मत्वेनैव भानं भवति। तथा हि गां दोग्धिपयः इत्यत्र क्षरणानुकूलव्यापारः क्षारणपर्यायः दुहेः अर्थः। पयः क्षारणात्मकव्यापारप्रयोज्य क्षरणस्य आश्रयत्वात् प्रधानं कर्म। गौस्तु क्षरणे अपादानं। गोः अपादानत्वम् उपेक्ष्य
संबंधित्वात्मना विवक्षायां कर्मत्वम्। अतः गोसंबंधी पयः कर्मकं दोहनम् इति भट्टोजीदीक्षित मते अर्थः। नागेशभट्टस्तु अपादानत्वादिरूपेण अविवक्षितं किन्तु कर्मत्वेनैव विवक्षितम् अकथितम्। एवं च गामदोग्धिपयः इत्यत्र गोकर्मकं पयः कर्मकं दोहनम् इत्येव बोधः। बलिं याचते वसुधाम् अत्र याच धातोः प्रार्थना अर्थः। वसुधा तस्य मुख्यं कर्म, तेन युक्तो बलिः अवधिः, अवधेः अविवक्षायाम् अनेन कर्मसंज्ञा भवति इति व्याख्यानं तत्त्वबोधिन्यां कृतं। किंच न हि याचनादेव अपायो भवति इति भाष्यवचनात् अत्र अपादानत्व प्राप्तिः नास्ति। अत्र अपादानादिकारकाणाम् अप्राप्त्या अकथितं चेति सूत्रेण कर्मसंज्ञा विधीयते इति श्रीमतः नागेशभट्टस्य व्याख्यानम्। अविनीतं विनयं याचते अत्र धातोः अर्थः अनुनयः। अविनीतं विनयाय अनुनयति इत्यर्थः। विनयस्य तादर्थ्य अविवक्षायाम् अकथितं चेति कर्मसंज्ञा इति तत्त्वबोधिनी टीकायाः व्याख्यानं। नागेशभट्टानुसारं तु अत्र याच धातोः स्वीकारानुकूल व्यापारो अर्थः। तत्र अपादानादिविषयाभावात् अनेन कर्मत्वं, याचनमात्रेण विनयसम्बन्धाभावात् न सम्प्रदानत्वं। तण्डुलान् ओदनं पचति, निर्वर्तनार्थस्य पचेः ओदनं मुख्यं कर्म, ओदनं निर्वर्तयति इत्यर्थः। तण्डुलास्तु करणत्व अविवक्षायाम् अकथितं कर्म। द्व्यर्थः पचिः इति प्रयोगे कर्तुरीप्सितमं कर्म इत्यनेनैव उभयोः कर्मसंज्ञा सिद्धा। दुहादिषु पचेः परिगणनम् अप्रामाणिकम् इत्यपि बहूनां मतं वर्तते। नागेशभट्टस्यापि अत्रैव सम्मतिः अस्ति। गर्गान् शतं दण्डयति अत्र ग्रहणार्थकः दण्डधातुः। शतं तस्य मुख्यं कर्म। गर्गाणाम् अपादानत्व अविवक्षायाम् अकथितकर्मत्वं भवति। भृजम् औरणद्धिगाम् अत्र गौः मुख्यं कर्म। भृजं तु अधिकरणत्व अविवक्षायाम् अकथितं कर्म। माणवकं पन्थानं पृच्छति, जिज्ञासितव्यार्थज्ञानानुकूलः अभिलाषादिरूपव्यापारः पृच्छ धातोः अर्थः। तत्र विषयतया पन्थाः प्रधानं कर्म, तज्ज्ञानं प्रति जनकतया आश्रयत्वात् माणवकः गौणं कर्म। माणवके करणत्वम् उपेक्ष्य कर्मत्वम्। वृक्षम् अविचिनोति फलानि अत्र फलानि प्रधानं कर्म। वृक्षो अपादानं, वृक्षस्य अपादानत्व अविवक्षायाम् अकथितकर्मत्वम्। माणवकं धर्मं ब्रूते शास्ति वा, माणवकाय धर्मं बोधयति इत्यर्थः। अत्र धर्मः प्रधानं कर्म, माणवकस्य सम्प्रदानत्व अविवक्षायाम् अकथितकर्मत्वम्। शतं जयति देवदत्तः अत्र ग्रहणानुकूलव्यापारः जयतेरर्थः। शतस्य प्रधानकर्मत्वं, देवदत्तस्य अपादानत्व अविवक्षायाम् अकथितकर्मत्वं बोध्यम्। सुधां क्षीरनिधिं मथनाति, क्षीरो दधेः सकाशात्, सुधां मन्थानदण्डभ्रमणेन उद्भावयति इत्यर्थः। अत्र सुधा प्रधानं कर्म, क्षीरो दधिस्तु उद्भवं प्रति अपादानं। तस्य अपादानत्व अविवक्षायाम् अकथितकर्मत्वं। देवदत्तं शतं मुष्णाति अत्र शतं प्रधानं कर्म, देवदत्तस्तु अपादानम्। अपादानत्वस्य अविवक्षायाम् अकथितकर्मत्वं। ग्रामम् अजां नयति हरति कर्षति वहति वा अत्र धातोः प्रापणम् अर्थः। अत्र अजा प्रधानं कर्म, ग्रामस्य अधिकरणत्व अविवक्षायाम् अकथितकर्मत्वम्। अत्र उक्तेषु सर्वेषु उदाहरणेषु यद् अकथितं कर्म भवति तत् सर्वत्र सम्बन्धित्वेन विवक्षायां भवति इति भट्टोजीदीक्षितस्य मतं वर्तते। नागेशमते तु कर्मत्वेन विवक्षितं भवति। अतः शाब्दबोधे उभयोः मते भेदः आयाति। यथा अजाकर्मकं ग्रामसम्बन्धिनयनम् इति भट्टोजीदीक्षितमते शाब्दबोधः, अपि च अजाकर्मकं ग्रामकर्मकं नयनम् इति नागेशमते शाब्दबोधः। अर्थनिबन्धनेयं संज्ञा बलिं भिक्षते वसुधां, माणवकं धर्मं भाषते अभिधत्ते वक्ति इत्यादि। परिगणित धातूनामर्थे अन्य धातु प्रयोगेपि अकथितं चेति कर्मत्वं भवति इति तात्पर्यम्। अतएव माणवकं धर्मं भाषते वक्ति इत्यादौ अपि एतत् सूत्रप्रवृत्तिः भवति इति भट्टोजीदीक्षितानाम् आशयः। किंच अत्र नागेशभट्टस्य सम्मतिः नास्ति। नागेशभट्टानुसारं येषाम् एतदर्थानां द्विकर्मकत्वम् इष्टं तेषां व्यापारद्वयार्थत्वेन कर्तुः इत्येव सिद्धम्। नागेशभट्टानुसारं तु दुह याचि रुधि प्रच्छि भिक्षि चीय ब्रू शासय इत्यष्टौ एव धातवः द्विकर्मकाः, न तु पचि दण्डि जी प्रभृतयः। नागेशानुसारं तु भाष्य परिगणित बहिर्भूतानाम् अंतर्भावित ण्यर्थकत्वे एव द्विकर्मकत्वम्। एवमस्ति भाष्ये परिगणनम्।
दुह्याचि रुधिप्रच्छि भिक्षिचियाम उपयोग निमित्तमपूर्व विधौ ब्रुविशासि गुणेन च यत् सचते तदकीर्तितमाचरितं कविना। सम्प्रति पूर्णतां प्रयाति अयं पाठ्यांशः। अद्य अस्माभिः अस्मिन् पाठे अनेके विषयाः अधीताः। सर्वतः प्रथमम् अस्माभिः द्वितीयायाः कारकद्वितीया कारकेतरद्वितीया इति भेदेन द्वौ भेदौ ज्ञातौ। ततः परमस्माभिः कर्मणः द्वैविध्यम् अपि अधीतम्। अस्माभिः ज्ञातं यत् कर्म द्विविधं भवति, ईप्सितं कर्म, ईप्सित भिन्नं च कर्म। ईप्सितं कर्म तद्भवति यत् कर्ता स्वक्रियया सम्बद्धुम् इच्छति। यथा बालकः विद्यालयं गच्छति इत्यत्र बालकः स्वगमनक्रियया विद्यालयं सम्बद्धुम् इच्छति। विद्यालयः ईप्सितं कर्म भवति। ईप्सित भिन्नं कर्म तावत् चतुर्विधं भवति। औदासीन्येन प्राप्यं, कर्तुः अनीप्सितं, संज्ञान्तरैः अनाख्यातम्, अन्यपूर्वकं चेति भेदेन। अस्माभिः अत्र कर्तुरीप्सिततमं कर्म इति सूत्रम् अपि अधीतम्। अपि च अस्माभिः तथा युक्तं चानीप्सितम् इत्यपि सूत्रम् अधीतम्। अत्र उदाहरणानि अपि अधीतानि। अस्माभिः ज्ञातं यत् ग्रामं गच्छन् तृणं स्पृशति इति औदासीन्येन प्राप्यस्य कर्मणः उदाहरणं वर्तते। अस्माभिः एतदपि ज्ञातं यत् ओदनं भुञ्जानः विषं भुङ्क्ते। अत्र विषं कर्तुरनीप्सितं कर्म वर्तते। संज्ञान्तरैः अनाख्यातं कर्म तावदस्माभिः अकथितं चेति सूत्रेण अधीतम्। अस्माभिः ज्ञातं यत् दुह याच पच दण्ड रुधि प्रच्छि चीभ्रु शासु जी मथ मुषां कर्मयुक् स्यात् अकथितं तथा स्यान्निह्रीकृष्वहाम्। अत्र परिगणित धातूनां प्रयोगे यत् कर्म अप्रधानं भवति तत् संज्ञान्तरैः अनाख्यातं कर्म उच्यते। अपि च अस्माभिः एतदपि ज्ञातं यत् सम्प्रदानादिसंज्ञायां प्राप्तायां यत् कर्म भवति तद् अन्यपूर्वकं भवति। मन्ये एतान् विषयान् भवन्तः अधिगतवन्तः स्युः। इतोपि भवन्तः अग्रे स्वाध्यायेन विषयान् ज्ञास्यन्ति। भवतां सर्वेषां कृते, भवितीनां सर्वासां कृते शुभकामनाः। धन्यवादाः। नमस्काराः।